स्कन्दः अथ द्वितीयोऽध्यायः फ्रम् श्लोका 28। विदेह उवाच भगवतः साक्षात् पार्षदान्वो मधुद्विषः भूतानि लोकानां पावनाय चरन्ति मानुषो देहः देहिनां क्षणभङ्गुरः दुर्लभं मन्ये वैकुण्ठ प्रियदर्शनम् आत्यन्तिकं क्षेमं पृच्छामो भवतो नखाः स्पृञ्चनार्धोऽपि सत्सङ्गश्रेवधृणृणाम् भागवतान् ब्रूतयदि न श्रुतये क्षमम् प्रपन्नः प्रपन्नाय दास्यति आत्मानमप्यजः नारद उवाच निमिना पृष्टा वसुदेव महत्तमाः प्रतिपूज्या ब्रुवन् प्रीत्या ससदसीरद्विजं नृपम् उवाच कुतश्चित् भयमच्युतस्य भुजोपासनमत्र नित्यम् उद्विग्न बुद्धेः सदात्मभावात् यत्र निवर्तते भीः
भगवता प्रोक्ता उपायाह्यात्मलब्धये सामविदुषां विद्धि भागवतान् हितान् आख्याय नरो राजन्न प्रमाध्येत कर्हिचित् भावन्मील्यवानेत्रेण स्खलेन्न पदेदिह कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वानुसृतस्वभावात् यद्यत् सकलं परस्मै नारायणायेति समर्पयेतत् द्वितीयाभिनिवेश तस्याद् ईशादपेतस्य विपर्ययो स्मृतिः यातो बुध आभजेतं भक्त्यैक एषं गुरुदेवतात्मा विद्यमानोऽपि अवभाति हि द्वयोः या स्वप्नमनोरथो यथा कर्म संकल्प विकल्पकं मनो भयं ततः स्यात्
भद्राणि रताङ्गपाणेः भद्राणि रथाङ्गपाणेः भद्राणि रथाङ्गपाणेः कर्माणि कर्माणि च यानि लोके कर्माणि जयानि लोके कर्माणि च यानि लोके गीतानि नामानि तदर्थकानि गीतानि नामानि तदर्थकानि गीतानि नामानि तदर्थकानि कालं विलज्जो विचरेद सङ्गः विलज्जो विचरेण सङ्गः वायं विलज्जो विचरेण सङ्गः भद्राणि रथाङ्गपाणेः कर्माणि कर्माणि च यानि लोके गीतानि नामानि तदर्थकानि वायं विलज्जो विचरेण सङ्गः एवं व्रतस्व प्रियनामकीर्त्या एवं व्रतस्व प्रियनामकीर्त्या एवं व्रतस्व प्रियनामकीर्त्या अनुरागो धृतचित्त उच्चैः असत्यतो रोदिति रौति गायति उन्मादवन् नृत्यति लोकबाह्यः रोदिति रौति गायति उन्मादवन् नृत्यति लोकबाह्यः वायुमग्निं सलिलं महिंच ज्योतिंषि सत्त्वानि दिशो समुद्रांश हरे शरीरम् च भूतं प्रणमेदनन्यः परेशानुभरो विरक्तिः अन्यत्र चैषत्रिक एककालः प्रद्यमानस्य यथाश्नतः स्युः पुष्टिक्षुदपायोऽनुघासम् युताग्रिं भजतोऽनुवृत्त्या विरक्तिर्भगवत्प्रबोधः भागवतस्य राजन्
परां शान्तिमुपैति साक्षात् वाच भागवतं ब्रूत यद्धर्मो यादृशो नृणाम् तरति यद्ब्रूते लिङ्गैर्भगवत्प्रियः हरिर्वाच सर्वभूतेषु यः पश्येत् भगवद्भावमात्मनः भूतानि भगवत्यात्मन्येष भागवतोत्तमः तदधीनेषु बालिशेषु द्विषत्सु च मैत्री कृपोपेक्षाय करोति समध्यमः भक्तायामेव हरये पूजाम्य श्रद्धये हता अते भक्तेषु च अन्येषु स भक्तः प्राकृतः स्मृतः इन्द्रियैरर्थान्यो न द्वेष्टि न हृष्यति मायामिदं पश्यन् स वै भागवतोत्तमः इंद्रिय प्राण मनोधियाम्यो
जन्माप्ययक्षुद्भयतर्ष कृच्छ्रैः संसारधर्मैरविमुह्यमानः हरेर्भागवतः प्रधानः कर्म बीजानां यस्य चेतसि संभवः निलयः स वै भागवतोत्तमः कर्म बीजानां यस्य चेतसि संभवः जन्म कर्मभ्यां न वर्णाश्रम जातिभिः तद्भिन्नहं भावो देहे वै स हरेः प्रियः स्वः परीति वित्तेषु वात्मनि वाभिदा मूलभूत समशातः स वै भागवतोत्तमः विभव हेतवेप्यकुण्ड स्मृतिरजितात्मसुरादिभिर्विमृग्यात् भगवत्पदारविन्दालवनिमिषार्धमपि यः स वैष्णवाग्र्यः भगवत उरुविक्रमाङ्घ्रिशाखानखमणिचन्द्रिकया निरस्ततापे समुपसीदता पुनः स प्रभवति चन्द्र इवोदितेऽर्कतापः समुपसीदता पुनः स प्रभवति चन्द्र इवोदितेऽर्कतापः
कथमुपसीदतां पुनश्च प्रभवति चन्द्रैवोदिचेततापः भगवतो विक्रमाङ्गयानिरस्ततापे हृदि कथमुपसीदतां पुनश्च प्रभवति चन्द्रैवोदिचेततापः हृदयं न यस्य साक्षात् हरिरवशाभिहितोऽप्यघौगनाशः सृजति हृदयं न यस्य साक्षात् हरिरवशाभिहितोऽप्यघौगनाशः सृजति हृदयं न यस्य साक्षात् हरिरवशाभिहितोऽप्यघौगनाशः रशनया धृताङ्घ्रिपद्मः स भवति भागवत प्रधान उक्तः विसृजति हृदयं न यस्य साक्षात् हरिरवशाभिहितोऽप्यघौगनाशः प्रणयरसनया धृताङ्घ्रिपद्मः स भवति भागवतप्रधान उक्तः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे द्वितीयोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां